अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रर्विश्वयोनिःशुचिश्रवाः रुद्रो बहुशिरा बभ्रर्विश्वयोनिःशुचिश्रवाः रुद्रो बहुशिरा बभ्रर्विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघश्चुचिरूर्जितः उपेन्द्रो वामनः प्रांशुरमोघश्चुचिरूर्जितः उपेन्द्रो वामनः प्रांशुरमोघश्चुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः
अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः अतीन्द्रियो महामायो महोत्साहो महाबलः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महाद्रिधृक् अनिर्देश्य वपुः श्रीमानमेयात्मा महाद्रिधृक् अनिर्देश्य वपुः श्रीमानमेयात्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः